नमो नमः। डॉक्टर आशीष मणि त्रिपाठी संज्ञको हम अद्य मम्मटाचार्य मतानुसारं ध्वनिभेदाः इति विषयम् आश्रित्य किंचित वक्तुकामोऽस्मि। साहित्यशास्त्रे विविधाः आचार्याः स्वकीयं मतम् उपस्थापितवन्तः। तत्र मम्मटाचार्यः वाग्देवतावतारः इति उपाधिना प्रसिद्धः यः आचार्यः, सः कथं ध्वनिभेदान् निरूपयति इति अहं किंचित् वच्मि। मम्मटानुसारं के ध्वनिभेदाः वयं द्रक्ष्यामः। तर्हि अत्र मम्मटाचार्येण भारतीयकाव्यशास्त्रे ध्वनिसिद्धान्तः, तस्य ध्वनिसिद्धान्तस्य अत्यन्तं महत्त्वं विद्यते। यतो हि साहित्ये ध्वनिमतिरिच्य कश्चनपि पदार्थः नावतिष्ठते। अत्र काव्यस्य सूक्ष्मतमं सौन्दर्यं व्यञ्जनाशक्त्या प्रकाशते। काव्यस्य यत् सूक्ष्मतमं तत्त्वं भवति तत् व्यञ्जनाशक्त्या प्रकाशते। आनन्दवर्धनस्य योगदानं ध्वनिपदे आनन्दवर्धनस्य महत्त्वपूर्णं योगदानं विद्यते। यतो हि आनन्दवर्धनाचार्यस्य यः प्रसिद्धिः अस्ति सः ध्वनिप्रतिष्ठापन परमाचार्यरूपेण विद्यते। आनन्दवर्धनाचार्येण ध्वन्यालोके ध्वनिसिद्धान्तः प्रतिपादितः। तत्र काव्यस्य आत्मा ध्वनिरिति प्रतिपादितः। पुनश्च मम्मटाचार्यः काश्मीरवास्तव्यः, काश्मीरे अस्य जन्मभूमिः, महान् आलङ्कारिकः आसीत्। तस्य ग्रन्थः काव्यप्रकाशः ध्वनिसिद्धान्तस्य व्यवस्थितं निरूपणं करोति। पुनश्च काव्यप्रकाशे ध्वनिविचारः, काव्यप्रकाशे अस्माभिः यदि ध्वनिविचारः क्रियते चेत् काव्यप्रकाशे काव्यप्रकाशस्य प्रमुखा शक्तिः विद्यते। व्यङ्ग्यार्थप्रधानं काव्यं ध्वनिकाव्यं। यत्र व्यङ्ग्यार्थस्य प्राधान्यं भवति तद् ध्वनिकाव्यम् इति उच्यते आचार्यैः। पुनः ध्वनिलक्षण इति विषयम् आश्रित्य यदि विचारः क्रियते चेत् यत्रान्यो अर्थः व्यज्यते स ध्वनिः, यत्र अन्यः अर्थः व्यज्यते तर्हि यत्रार्थः शब्दो वा तमर्थमुपसर्जनी कृतस्वार्थौ व्यङ्क्तः काव्यविशेषः सध्वनिरिति सूरिभिः कथितः इति ध्वन्यालोके आनन्दवर्धनाचार्येण भणितं यत् यत्र अर्थः शब्दो वा स्वकीयम् अर्थम् उपसर्जनीकृत्य अन्यः अर्थः यदि अभिव्यङ्क्तः तर्हि यः अन्यः अर्थः अभिव्यङ्क्तः सः ध्वनि इति नाम्ना व्यपदिश्यते, सः ध्वनिः इति कथ्यते। शब्दार्थौ गौणत्वेन स्थितौ भवतः व्यङ्ग्यार्थश्च प्रमुखरूपेण स्थितो भवति। यतो हि काव्यप्रकाशे ध्वनिपदं कथं प्रयुक्तम् इति विचारः क्रियते चेत् प्रथमोल्लासे आचार्येण मम्मटेन उत्तमकाव्यस्य लक्षणनिरूपणप्रसङ्गे इदम् उत्तममतिशयिनी व्यङ्गे वाच्यात् ध्वनिर्बुधैः कथितः। अर्थात् उत्तम काव्यस्य यत् लक्षणं विद्यते तत्र वाच्यात् अतिशयिनी, वाच्यात् यस्य अर्थस्य प्राधान्यं विद्यते, यस्य अर्थस्य चमत्कारित्वं विद्यते, इदम् उत्तमम् अतिशयिनी व्यङ्गे वाच्यात्, वाच्यात् व्यङ्गे अतिशयिनी इदम् उत्तमं काव्यं ध्वनिः इति बुधैः आलङ्कारिकैः स्वीकृतं विद्यते। पुनः ध्वनिसिद्धान्तस्य रचनाक्रमः कः इति अस्माभिः अवगम्यते चेत्
शब्दस्त्रिधा शब्दाः त्रिप्रकारकाः भवन्ति ते च वाचकः लक्षकः व्यञ्जकश्चेति। वाचकशब्दस्य अर्थः वाच्यार्थः, लक्षकशब्दस्य लक्ष्यार्थः, व्यञ्जकशब्दस्य अर्थः व्यङ्ग्यार्थः। व्यङ्ग्यार्थप्रधानता यत्र भवति स ध्वनि इति कथ्यते। पुनः अस्माभिः यदि ध्वनिभेदाः कियन्तो ध्वनिभेदाः आचार्येण मम्मटेन निरूपिताः प्रमुखरूपेण चेत् सर्वप्रथम ध्वनिभेदाः अभिधामूला ध्वनिः, लक्षणामूला ध्वनिः। अभिधामूला ध्वनेः उभौ भेदौ असंलक्ष्य क्रम व्यंग्य ध्वनिः, संलक्ष्य क्रम व्यंग्य ध्वनिः। पुनश्च लक्षणामूला ध्वनेः अर्थांतर संक्रमित वाच्य ध्वनिः, अत्यंत तिरस्कृत वाच्य ध्वनिः। पुनश्च अभिधामूला ध्वनौ असंलक्ष्य क्रम व्यंग्य ध्वनेः एको भेदः, संलक्ष्य क्रम व्यंग्य ध्वनेः 15 भेदाः, अर्थांतर संक्रमित वाच्य ध्वनेः एकः भेदः, अत्यंत तिरस्कृत वाच्य ध्वनेः एकः भेदः। इदं ध्वनि उत्तम काव्य रूपेण अस्माभिः काव्यशास्त्रे पठ्यते, स्वीक्रियते। पुनः संलक्ष्य क्रम व्यंग्य ध्वनेः कथं 15 भेदाः संजाताः इति वयं पश्यामः चेत् शब्दशक्त्युद्भव ध्वनिः, अर्थशक्त्युद्भव ध्वनिः, उभयशक्त्युद्भव ध्वनिः। शब्दशक्त्युद्भव ध्वनिः पुनः द्विधा वस्तुध्वनि अलंकारध्वनिः इति नाम्ना भवति। तर्हि वस्तुध्वनि अलंकारध्वनि इति भेदेन शब्दशक्त्युद्भव ध्वनिः द्विधा विभज्यते। पुनः अर्थशक्त्युद्भव ध्वनिः 12 प्रकारकाः भवति। स्वतः संभवी कवि प्रौढ़ोक्त सिद्धिः, कवि निबद्ध वक्तृ प्रौढ़ोक्त सिद्धि इति भेदेन त्रिधा विभज्यते। पुनश्च एतेपि त्रिधा ये भेदाः सन्ति तेपि वस्तुना वस्तुध्वनिः, वस्तुना अलंकारध्वनिः, अलंकारेण वस्तुध्वनिः, अलंकारेण अलंकारध्वनिः इति भेदेन स्वतः संभवी चतुर्धा विभज्यते। पुनः कवि प्रौढ़ोक्त सिद्धावपि वस्तुना वस्तुः, वस्तुना अलंकारः, अलंकारेण वस्तुः, अलंकारेण अलंकारः इति चतुर्धा विभज्यते। पुनः कवि निबद्ध वक्तृ प्रौढ़ोक्त सिद्धा या ध्वनि विद्यते सोपि वस्तुना वस्तुः, वस्तुना अलंकारः, अलंकारेण वस्तुः, अलंकारेण अलंकारः इति आहत्य अर्थशक्त्युद्भव ध्वनिः 12 प्रकारकाः। तर्हि कथं 12 प्रकारकाः? स्वतः संभवी 4 भेदाः, स्वतः संभविना 4 भेदाः, कवि प्रौढ़ोक्त सिद्धेः 4 भेदाः, कवि निबद्ध वक्तृ प्रौढ़ोक्त सिद्धेः 4 भेदाः। तर्हि शब्दशक्त्युद्भव ध्वनिः उभौ भवतः, अर्थशक्त्युद्भव ध्वनिः 12 प्रकारकाः, उभयशक्त्युद्भव ध्वनिः पुनः उभयशक्त्युद्भव ध्वनिः 1 प्रकारकः। आहत्य 12, 2, 14, 1, 15 संलक्ष्य क्रम व्यंग्य ध्वनेः 15 भेदाः एवं प्रकारेण आचार्येण मम्मटेन काव्य प्रकाश ग्रंथे निरूपितः। पुनः असंलक्ष्य क्रम व्यंग्य ध्वनि तस्य भेदः एकः, संलक्ष्य क्रम व्यंग्य ध्वनि तस्य भेदः 15 भेदाः अस्माभिः पूर्वं पठितं। पुनः शब्दशक्त्युद्भव ध्वनिः तस्य 2 भेदौ, अर्थशक्त्युद्भव ध्वनिः तस्य 12 भेदाः, उभयशक्त्युद्भव ध्वनिः तस्य 1 भेदः। अर्थांतर संक्रमित वाच्य ध्वनिः, अत्यंत तिरस्कृत वाच्य ध्वनिः, अर्थांतर संक्रमित वाच्य ध्वनि एतस्यापि एको भेदः, अत्यंत तिरस्कृत वाच्य ध्वनि एतस्यापि एको भेदः। तर्हि आहत्य एतेषां यदि गणना अस्माभिः क्रियते चेत् अत्र 18 भेदाः
आहत्य अष्टादश भेदाः ध्वनेः सम्भवन्ति। एतेषु उभयशक्त्युद्भवो ध्वनिः यः विद्यते, उभयशक्त्युद्भवो ध्वनिः सः ध्वनिः केवलं वाक्ये सम्भवति। अष्टादश भेदात्मकेषु ध्वनिभेदेषु यः उभयशक्त्युद्भवो ध्वनिः अस्ति स ध्वनिः केवलं वाक्ये सम्भवति। अन्ये ये शेषाः सप्तदश भेदाः भवन्ति ते पदगतं वाक्यगतं च भवन्ति। तर्हि सप्तदश भेदाः पदगतं वाक्यगतम् इति योजयित्वा एतेषां भेदाः 34 भेदाः भवन्ति। एवं प्रकारेण मम्मटाचार्येण निरूपितं। पुनः अग्रे सरामः चेत् तर्हि अर्थशक्त्युद्भवो ध्वनिः, उभयशक्त्युद्भवो ध्वनिः, शब्दशक्त्युद्भवो ध्वनिः आहत्य 34 भेदाः मम्मटाचार्येण एतावत्पर्यन्तं निरूपिताः। पुनः आचार्यो वदति अर्थशक्त्युद्भवो ध्वनेः प्रबन्धगतोपि 12 भेदाः भवन्ति। प्रबन्धगतोपि 12 भेदाः भवन्ति। तर्हि गतोपि ये 12 भेदाः भवन्ति तर्हि 34 पुनश्च 12 भेदाः इतोपि युक्ताः भवन्ति। तर्हि एतेषां संख्या 47 भवति। 47 भवति। पुनः असंलक्ष्य क्रम व्यंग्य ध्वनेश्चत्वारो भेदाः इतोपि पदांशगत, वर्णगत, रचनागत, प्रबंधगत। यतो हि असंलक्ष्य क्रम व्यंग्य ध्वनेः भेदानाम् अनन्तत्वाद् एक भेदो हि गण्यते। पूर्वम् असंलक्ष्य क्रम व्यंग्य ध्वनेः अस्माभिः केवलम् एकः भेदः एव ज्ञातः पठितः, परंतु सभेदः पदांशगत, वर्णगत, रचनागत, प्रबंधगत भेदेन तस्य 4 भेदाः भवन्ति। तर्हि पुनः तर्हि 34 भेदाः अर्थशक्त्युद्भवो ध्वनेः प्रबन्धगतोपि 12 भेदाः भवन्ति। पुनः अतः 34 भेदाः 12 भेदाः एकः असंलक्ष्य क्रमव्यङ्ग्य ध्वनेः इति योजयित्वा 47 भेदाः अत्र 34 12 एकः उभयशक्त्युद्भवो ध्वनेः भेदः इति आहत्य 47 भेदाः जाताः। पुनश्च असंलक्ष्य क्रमव्यङ्ग्य ध्वनेश्चत्वारो भेदाः इतोपि पदांश, वर्ण, रचना, प्रबन्धगताः सम्भवन्ति। तर्हि पदांशगतः एकः भेदः, वर्णगतः अपरः भेदः, रचनागतः तृतीयो भेदः, प्रबन्धगतः चतुर्थः भेदः। अतएव आहत्य ध्वनिभेदाः 47 पुनश्च 4
एक पंचाशत् जाताः एक पंचाशत् ध्वनि भेदाः मम्मटाचार्येण स्वकीय काव्य प्रकाश नाम के ग्रंथे निरूपिता तदि अतएव मम्मटाचार्येण उक्तं भेदास्तदेक पंचाशत्। पुनः वस्तुध्वनि यत्र विचारकेण कश्चन गूढ़ार्थस्तत्त्वं वा व्यज्यते सा वस्तुध्वनिः इति अस्माभिः कथ्यते। वस्तुध्वनि उदाहरणं गतोस्तमर्कः यदि कश्चन वदति सूर्यः अस्तंगतः इति वदति तर्हि प्रत्यक्षार्थः सूर्यास्तः इति एव अर्थः आयाति परन्तु व्यङ्ग्यार्थः कार्यसमापनं कश्चन आपणिक मध्ये यदि कश्चन सूर्यः अस्तंगतः इति उच्यते तर्हि आपणं पिधातव्यमिति आयाति। चौराणां मध्ये उच्यते चेत् चौरकार्ये प्रवर्ततामिति अर्थः अवगम्यते। पुनः अलङ्कारध्वनिः यत्र व्यञ्जितः अर्थः कश्चित् अलङ्कारं बोधयति सः अलङ्कारध्वनिः उच्यते। तस्य सामान्यरूपेण अस्माभिः मुखं चन्द्र इव अत्र उपमालङ्कारस्य ध्वनिः अत्र अस्माभिः ध्वन्यते। पुनः रसध्वनिः यत्र काव्ये रस एव प्रमुखतया व्यज्यते स एव रसध्वनिः नाम्ना व्यपदिश्यते। अयं श्रेष्ठतमः ध्वनिः काव्यस्य प्राणभूतः ध्वनिः काव्यस्य प्राणतत्त्वमिति अस्माभिः मन्यते। रसध्वनिरुदाहरणं यथा काव्यप्रकाशे आचार्येण मम्मटेन उपस्थापितं शून्यं वासगृहं विलोकशयनादुत्थाय किञ्चित् क्षणैर्निद्रा व्याजमुपागतस्य सुचरं निर्वर्ण्यपत्युर्मुखं विश्रब्धं परिसुम्भ्य जातपुलकामालोक्य गण्डस्थलीं लज्जानम्रमुखी प्रियेण हसता बाला चिरं चुम्बिता। पुनः अभिधामूलक ध्वनि यत्र अभिधा शक्ति मूलकः वाच्यार्थः भवति सः अभिधामूला ध्वनि भवति तस्मात् व्यङ्ग्यार्थः प्रकटते। तथा नीलोत्पलदलश्याम इत्यादि उदाहरणे यतोहि विस्तारेण यदि क्रियते चेत् अधिकः समयः गच्छति अतएव नीलोत्पलदलश्याम इति वर्णस्य माध्यमेन गूढव्यञ्जना अत्र प्रकटीभवति। पुनः लक्षणामूलध्वनि यदि अस्माभिः पश्यते यदि अस्माभिः द्रक्ष्यते चेत् यत्र मुख्यार्थस्य असंभवे लक्षणा प्रवर्तते यत्र मुख्यार्थस्य असंभवे लक्षणा प्रवर्तते तदा यह ध्वनि प्रवर्तते सा लक्षणामूला ध्वनिः तस्मात् व्यङ्ग्यार्थः निष्पद्यते। उदाहरणरूपेण लक्षणामूलक ध्वनिः उदाहरणं यदि अस्माभिः द्रक्ष्यते चेत् गङ्गायां घोषः अत्र लक्षणया तटप्रदेशबोधः व्यङ्ग्यार्थश्च शैतत्वपावनत्वस्य प्रतीतिः इति अस्माभिः अवगम्यते। ध्वनिसिद्धान्तस्य साहित्ये प्रभावः कः तर्हि काव्यस्य गाम्भीर्यं काव्ये किं गाम्भीर्यम् अस्ति तद् ध्वनिना एव अस्माभिः प्रकाशयितुं शक्यते। रसस्वादस्य आधार एव ध्वनिः विद्यते। पुनः उपसंहरामः चेत् मम्मटाचार्यमतानुसारं ध्वनिः काव्यस्य आत्मतत्त्वं रसध्वनिः सर्वश्रेष्ठा विद्यते। संदर्भग्रन्थाः मम्मटाचार्यस्य काव्यप्रकाशः आनन्दवर्धनस्य ध्वन्यालोकः विश्वनाथस्य साहित्यदर्पणः। धन्यवादः नमो नमः। तर्हि संक्षेपेण आचार्य मम्मटाचार्येण स्वकीय काव्यप्रकाश नामके ग्रंथे यह ध्वनि भेदः निरूपितः तस्य भेदस्य दिग्दर्शनम् एव अत्र अस्माभिः कृतं विद्यते। इतोपि एतेषां भेदानाम् अर्थज्ञानम् उदाहरणज्ञानं तथा च किञ्चित् तेषां तात्पर्यम् इति अस्माभिः यदि विचार्यते चेत् बहु बृहत् विषयः अयं विद्यते। अतएव केवलं दिग्दर्शनमात्रेण 15 निमेषात्मकः यः चलचित्रः अस्माभिः यत्र निर्मीयते अस्मिन् 15 निमेषात्मके चलचित्रे केवलं मात्र 1/50 यः भेदः काव्यप्रकाशे आचार्येण मम्मटेन निरूपितः तस्य केवलं दिग्दर्शनम् अत्र कृतं। कथम 1/50 भेदाः मनसि अवधार्यम् इति विचिन्त्य एते 1/50 भेदाः अस्माभिः अत्र निरूपिताः। पुनश्चाग्रे शंकर संसृष्टि भेदः अपि आचार्येण मम्मटेन क्रियते। तत्र शंकर संसृष्टि भेदः यदि युज्यते चेत् तर्हि तत्र आयाति वेदखाब्दिवियच्चन्द्राः इत्यादि कारिकया तत्र आचार्येण मम्मटेन इतोपि अनंत भेदाः
भवितुम् अर्हति ध्वनेः। अतएव एतावत् कृत्वा अत्रैव अहम् उपसंहरामि। नमो नमः, धन्यवादाः।